श्री विष्णु अष्टोत्तर शतनाम स्तोत्रम्। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवासमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम्। व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवासमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं
हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसंप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवासमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसंप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः
वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं
सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवासमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः
वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं
सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः
वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः वासुदेवं हृषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवत्सं गरुडध्वजं वाराहं पुण्डरीकाक्षं नरसिंहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दृष्टदमनं भूगर्भं पीतवाशमं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं हयग्रीवं भीमं रुद्रभवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं
सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसम्प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणम् ज्योतिरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थितं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थं चलं ज्ञानादं परमं प्रभुं योगीशं योगिनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय सा भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायण सहस्राणि कन्यादान शतानि च गवां लक्ष्य सहस्राणि भुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः।